अस्य देवदेवस्य भगवतो नारायणस्य श्रीपरे प्रणोत्तमस्य श्रीनिवासस्वामिनः वैवाहिकोत्सवाङ्गर्भाङ्गेन जले वर्णमावायामे सहोदमावायामे रत्नाम्बरमावायामे याजस्पदमावायामे प्रजेतमावायामे वरुणाय नमः इदमासनं आर्घ्यपाद्याचमनयाद चतुरोपचारां समर्पयामे नानाविधपरुणदर्शमाने पूजयामे ओम वरुणाय नमः सहोदय नमः रत्नाम्बराय नमः याजस्पदये नमः प्रजेतये नमः वरुणाय नमः इदं नानाविधपरुणदर्शमाने पूजयामे गुरोभागं निवेदयामे ताम्बूलं निवेदयामे आवाहनार्थं देवताभ्यो नमः रोजां समर्पयामे सुपेदादब्रह्मब्रह्मन्तु कारके पाञ्चभौतिकमावाहयामे जले वर्णमावाहयामे अदौ शक्तेनाराधनं कृष्णं कृष्णेनं सकलविदं प्रौढधैन्यानादमुद्धाचक्रेकदलगेशङ्कदण्डौ ददानं शुभाङ्गं च पनमकटं वेदवत्नं जाये सर्वपत्नीसोत्रपते जयासमेतं कृष्णसेनाय नमः ओं पद्माकारमण्डले कृष्णसेनमावाहयामे शान्तमावाहयामे आदमावाहयामे अमितमावाहयामे नित्यानुपायनमावाहयामे तद्दक्षिणे सोत्रपतिमावाहयामे वामे जयमावाहयामे सोत्रपते जयासमेत कृष्णसेनाय नमः आवाहयामे ध्यायामे ध्यानं समर्पयामे आवाहयामे आसनं समर्पयामे आर्घ्यपाद्याचमनयान चतुरोपचारां समर्पयामे ऋषक्सेनाय नमः नानाविधपरुणपत्रपुष्पाणि पूजयामे ओं ऋषक्सेनाय नमः शान्ताय नमः हराय नमः अमिताय नमः अनपाय नमः स्तोत्रवत्ये नमः जयाय नमः स्तोत्रवते जयासमे ऋषक्सेनाय नमः नानाविधपरुणपत्रपुष्पाणि पूजयामे गोपदीपालङ्करणार्थमत्राम्बायामे गुणोभागं निवेदयामे ताम्बूलं निवेदयामे आवाहनार्थं देवताभ्यो नमः पुनरार्घ्यपाद्याचमनयान चतुरोपचारां समर्पयामे सुप्रेतः भवन्तु समन्याहं करोमि तद्भोक्तमस्तु राजाधिप्रिय दाम्राजापते साम्यन्तु गौराणे साम्यन्तु पापाने साम्यन्तु शुभानेतः शुभान्वद्धन्तां शुभाने साम्यन्तु गौराणे साम्यन्तु पापाने साम्यन्तु शुभानेतः शुभान्वद्धन्तां शुभाने साम्यन्तु गौराणे साम्यन्तु पापाने साम्यन्तु शुभानेतः शुभान्वद्धन्तां शुभाने अतो देवा अवन्दनाय सप्तदामहे इदं विष्णुचक्रमे दानि तदे पदं समूढपश्चपाघं सुरे त्रेण पदाचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णोत्कर्माणि वस्तते ततो रथानि पद्पते इन्द्रतयज्जुस्तकः तद्विष्णोत्परमं पदघं सदा पश्यन्ति सूरयः दिवि वाचक्तुरादिदं तद्मे प्रास पन्नवोदाग्रवां दस्तनुदे विष्णोद्यत्परमं पदं भद्रं कर्णे मिष्णयाम देवाः भद्रं पश्ये रंगे सुष्ठुभागं शुभे ओं पुण्यमस्तु शुभमस्तु आयुष्यमस्तु आरोग्यमस्तु अचलेश्वर्यमस्तु अप्रततमस्तु शुभमस्तु शुभपक्वस्तु अविघ्नमस्तु पुण्याहमेव कुरुते वैवाहिकोत्सवाङ्गर्भागपूजने स्वस्ति भ्रमन्तु विश्ववेदाः स्वस्ति नष्टान्महेष्णेमि ददातु वैवाहिकोत्सवाङ्गर्भागपूजने भ्रमन्तु शुद्धास्महम्ये यमि तदेन्नो अस्तु अनुराधानभिषा वर्धयन्तः सदं देवे मसदिधास्तवीराः नमो नमो भूतजायमानो नाङ्गे दृशसा मे चक्रे भागं देवे द्यवतदाज्या चन्द्रमा आसरदीर्घमायुः विद्धुन्न वज्यादपुण्यः वृद्धिः समृद्धिः सर्वसमृद्धिः आपोष्टमयोपवातानोद्यतदातन महेरणाय चक्रे यो वसवत मोटदस्य बाधेतनः सुतदेर्वमातरः तस्मादनं गमामव यशक्तया इजिन्वदा आपोजनय राजनः पवमानसुवज्जनः पवित्रेण वेचर्षणेः एक भूता सापुनातमः पुनन्तमादेव जनाः पुनन्तमनमोदयः पुनन्तविश्वायवः यादवेद पवित्रवद पवित्रेण पुनाहिमः शुक्रेण व्यजयद्यद अग्ने कृत्वाग्नगम्प्रणो एतेव धर्मचषे ब्रह्मतेन पुनेमहे उपाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनेमहे वैश्वदेवे पुनते देव्यागादे यस्य भक्तिस्तुनो भवेत पुष्टाः तया वदन्त शतमाध्येषु वयज्ञस्यामपि तयोदयेन वैश्वानस्मिर्मापुनादो वातप्राणेनेषु रमयोगोः जावा पृथिवी पयसापयोभिः सुतापरे यज्ञेमा पुनीतां रद्भेजवदश्चभिः वशिष्ठेते ममन्मिभिः अग्ने दक्षेः पुनाहिम येन देवा बोधतः येनापो दिव्यङ्गतः तेन
दिव्येन ब्रह्मण इदं ब्रह्म मुनिमे एक भौमा नेरज्येते ऋषभे समृतगम्रजं सर्वं स परमस्नादे स्वततं मातुरिष्ण पौमानिर्यो अध्येते ऋषभे समृद्धोरसः तस्मै सरस्वते नमः क्षरगं सर्वैर्मधुरगं पौमाने स्वस्तेने सुदगाहे पयास्पते ऋषभे समृद्धोरसः ब्राह्मणेषुदगं पवमानति सन्तुनः इमं लोकमदो अमं कामान् समर्दयन्तुनः देवे देवे समाप्रुताः पौमाने स्वस्तेने सुदगाहे कथस्ततः येन देवा पवित्रेण आत्मानं पुनदेशतः तेन सस्तदारेण पवमान्यं वरन्तमां राजावत्यं पवित्रं सतोज्यमगं हिरण्मयं तेन ब्रह्मविदोऽयं पूतं ब्रह्म पुनीमहे इन्द्रस्तुने देशहमा पुनादो सोमस्वश्चवनः समेत्य यमो राजा प्रभृणात्मा जातवेदो मुद्यञ्च पुनादो तच्चज्ञोदावणीमहे गातं यज्ञाय गातं यज्ञपतये दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्जं दिगादभेषजम् चन्ना अस्तु द्विपदे संसृष्पदे ओम शांति शांति शांति। दक्षिणाद्य अंतिमासा पितरो देवते जोमाद्यन्तां वेद्य आमदसे गन्धर्वात्तरते वर्ते जोमाद्यन्तां वेद्य आमदसे ज्ञपद संवत्सरते जोमाद्यन्तां उद्वाय आमदसे औषधयवनस्ते जोमाद्यन्तां अदरायां दशना गेते जोमाद्यन्तां पुण्याहमेव कुरुते पुण्याहं ब्रवन्तो ब्रवन्तु पुण्याहं ब्रवन्तो ब्रवन्तु पुण्याहं ब्रवन्तो ब्रवन्तु वृषक्तेनाय नमः वरुणाय नमः यदा तान् वृषापदां चापयामि क्षेमार्थं शोभनार्थं पुनरागमनाय च। नित्य कल्याणोत्सव प्रिय गोविंदा गो नैको अजामिल एव पाप जलधिं संतीर्णवन्नामतः प्रह्लादोऽपि गजेन्द्र भूप्रभृतयो दुःखम्बुधे स्तारिताः यन्नामस्मरणामृताम्बुधि निमग्नो अद्यापि गौरीपतिः यध्याने निरता प्रजापतिमुखाः प्राप्ता महावैभవం। ఇది ఆ గోవిందుని యొక్క నామస్మరణం యొక్క విశేషమండి. మహానుభావుడు వేదవ్యాస యతీంద్రులు తమ యొక్క ఆదిత్య పురాణంలో అంటారు, భాగవతంలో అజామిలుడనేటువంటి మహానుభావుడు నారాయణ అంటూ చివరి దశలో కుమారుడిని పిలిచి, భగవంతుడిని కాక కుమారుడినే పిలిచి, ఆ కుమారుడి నామం అదే అవ్వడం చేత భగవన్నామస్మరణ మహాఫలితాన్ని పొంది పాపం నుంచి దూరమయ్యాడు అంటారు. ఆయన ఒక్కడే కాదు, ప్రహ్లాదుడు, గజేంద్రుడు ఇద్దరు స్వయంగా కూడా ఆ భగవన్నామస్మరణ విశేషంతో దుఃఖ సముద్రం నుంచి దాటుకున్నారు. పుణ్యాత్ములారా, ఏ దేవదేవుని యొక్క దివ్యమైనటువంటి నామస్మరణ విశేషం చేత మోహితుడై ఈనాటికి కూడా గౌరీపతి అయినటువంటి ఆ పరమేశ్వరుడు నిరంతరం రామనామ స్మరణ చేత స్వయంగా తాను తరిస్తూ విశ్వాన్ని తరింపజేస్తూ ఉన్నాడు. బ్రహ్మదేవుడు మొదలైనటువంటి వాళ్ళు ఆ భగవన్నామస్మరణ విశేష తపఫలితం చేత అనంతమైనటువంటిగా అనిపించేటువంటి విశ్వరచనను చేస్తూ చాలా గొప్పదైనటువంటి వైభవాన్ని పొందుతున్నారని సెలవిస్తాడు. అటువంటి ఆ దివ్యమైన భగవన్నామస్మరణ మహామహిమకు ఆధారభూతమైనటువంటి ఆ పరమాత్మ అదిగో నిత్య కళ్యాణోత్సవ ప్రియుడు గోవిందుడుగా, ఆనంద నిలయుడుగా చక్కగా తాను కొలువుండి స్వర్ణ సింహాసనం మీద నుంచి యజమానిగా తాను స్వయంగా కళ్యాణోత్సవ విశేషంలో భాగంగా యజమానిగా తాను స్వయంగా స్వస్తి పుణ్యాహవాచనాన్ని ఆచరించి తన యొక్క నిత్య కళ్యాణానికి తరలిరమ్మని బ్రహ్మాది దేవతలను తానున్నటువంటి స్థానం నుంచి ఈశాన్య దిగ్భాగంలో
చక్కగా వేదిక మీద బ్రహ్మాది దేవతలను ఆయా పేర్లతో సమంత్రకంగా ఆహ్వానించి చాలా చక్కనైనటువంటి కళ్యాణోత్సవ విశేషంలో భాగంగా అంకురారోపణం అనేటువంటి సద్యో అంకురారోపణం అనేటువంటి కార్య విశేషాన్ని నిర్వహింపజేసుకుంటున్నాడు ఆ పరమాత్మ. ఈ దేవదేవుని యొక్క దివ్య వైభవ విశేషం స్వయంగా అనుభవించినటువంటి మహాత్ములు ప్రజాపతి బ్రహ్మగారు మొదలైనటువంటి వాళ్ళందరూ సాక్షిభూతులుగా ఉండగా ఆ భగవంతుడిని నోరారా పిలిచి ఆ భగవన్ నామస్మరణ మహామహిమ విశేషం చేత ధన్యులవుదాం, ఆయన అనుగ్రహాన్ని పొందుదాం. లక్ష్మీరమణ గోవిందా. पुराणानां अस्य देवदेवस्य भगवतो नारायणस्य परे प्रणोत्तमस्य जन्मादस्वामनः वैवाहिकोत्सवाङ्गर्वाङ्गं प्रतिशरपूजाञ्च करिष्ये. ॐ शेषमावाहयामि, नागराजमावाहयामि, अनन्तमावाहयामि, सहस्रमावाहयामि, रक्षाबन्धनयोधाभ्यो नमः आवाहयामि, ध्यायामि, ज्ञानं समर्पयामि, आवाहयामि, आसनं समर्पयामि, आर्घ्यपाद्याचमनयामि, चित्रोपचारां समर्पयामि, नानाविधपरिमलपत्रपुष्पाणि पूजयामि. ॐ अनन्ताय नमः, शेषाय नमः, नागराजाय नमः, सहस्रदीर्घाय नमः. द्रौपदीपालङ्करणार्थमक्षरां धारयामि, गुरोभागं निवेदयामि, ताम्बूलं निवेदयामि, आवाहनार्थाभ्यो नमः. पुनरार्घ्यपाद्याचमनयामि, चित्रोपचारां समर्पयामि. सुप्रेतासप्रसन्नो भवन्तु. हरे ओम स्वस्ति नो ओम अमेतामस्विना भगस्वस्ति देव्यादितिर्नर्वणः स्वस्ति भुषासुरो धराधन स्वस्ति द्यावा अप्रतवे सुचेतनः स्वस्ति एवायुम बब्रवामहे सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वागणं स्वस्ति स्वस्त्यादित्याः सो भवन्तु नः विश्वे देवानुअध्या स्वस्ति वैश्वानुसुरग्नं स्वस्ति देवा वन्ध्रवः स्वस्ति स्वस्तिनो रुद्रक्पाद्वामसः स्वस्ति मित्रावरुणः स्वस्तिपत्ये रेवते स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो रते कृते स्वस्ति वन्दामनुत्रेम सूर्या चन्द्रमसाधवः पुनर्दासंगमे स्वस्ते अनन्ताध्यक्षामरिष्टने मे महद्भूतं वायुसं देवतानाम् असुरग्निमिन्दासकपद्यस्व नावामेवारुहेम अहमचमाङ्गे रसङ्गयं स्वस्तात्रेमनुदात्राक्षं प्रतपानिर्जनं प्रपद्ये स्वस्ति सम्पादेष्णवेन्नो अस्तु ध्रुवन्ते राजा वरुणो ध्रुवन्ते वो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्नेश्च राष्ट्रं धारयतां ध्रुवं शुभगं शुभम्. ओम नमो वेंकटेशाय पुरुषाय महात्मने महानुभावाय महामायिने अमेय कर्मणे स्थलेषु दुर्गेषु जलेषु खेषु गर्भेष्वरण्येषु च कैतवेषु नाम्नैव भाव्यं खलु सर्वलक्षणं मायाविनो విశ్వకుటుంబినస్తే. భగవానుని యొక్క దివ్య వైభవ విశేషాన్ని నిరంతరం తలచి విశ్వాన్ని మరిచి తనలోనే పొంగిపోతాడు మహానుభావుడు వేదవ్యాస యతీంద్రుడు. అద్భుతమైనటువంటి సమస్తమైన కర్మలకు ఆధారభూతమైన విశ్వంలో తనదైనటువంటి మాయాశక్తి చేత విశ్వాన్ని సృష్టించి తన చుట్టూ తిప్పుకునేటువంటి ఆ విశ్వసూత్రధారి మహాత్ముడైనటువంటి పరమపురుషుడు మహాత్మా గోవిందా మీకు నమస్కారం. ఏమాత్రం ఎవరు కూడా తేరిపార చూడడానికి వీలు కానటువంటి అద్భుతమైన కర్మలను నిరంతరం నిర్వహించేటువంటి మహాస్వామిన్ మీ దివ్యమైనటువంటి నామస్మరణాన్ని చేస్తే చాలు. క్లిష్టమైనటువంటి స్థలాల్లో కానీ, పోవడానికి వీలు కానటువంటి అరణ్యాల్లో కానీ, మాతృగర్భంలో కానీ, ఎక్కడ కానీ ఏ విధమైన దుఃఖం కలగదు కదా మహానుభావ అంటూ విశ్వకుటుంబి అయినటువంటి విశ్వమే నీ కుటుంబంగా కలిగినటువంటి ఓ మహానుభావ గోవింద,
మీ యొక్క నామస్మరణ అనేటువంటి దివ్యమైన ఔషధం సమస్తమైన దుఃఖాలను కూడా దూరం చేస్తుందని పొంగిపోతూ నుతిస్తూ ఆ భగవంతుని యొక్క దివ్య వైభవ విశేషంలో తాను ఎంతో ఆనందాన్ని పొందుతాడు మహానుభావుడు వేదవ్యాస యతీంద్రులు సాక్షిభూతంగా సమస్తమైన భక్తులకు. అలాంటి అమేయమైనటువంటి కర్మలను నిర్వహించేటువంటి ఆ ఘటన సమర్థుడు ఇదిగో ఈనాడు మనం చూస్తున్నటువంటి అందమైన రాకుమారుడుగా చక్కని కాంతి కిరణాలు వెదజల్లేటువంటి దివ్యమైన రత్నాలు పొదిగిన కిరీటాన్ని తాను స్వయంగా ధరించి అంగరంగ వైభోగంగా శ్రేష్టమైనటువంటి అలంకారాలతో అదిగో దీక్షాదక్షుడై కంకణాన్ని ధరిస్తూ ఉన్నారు. ఏడుకొండలవాడ వెంకటరమణ सुमंगले दियं वदो हिमागं समेधपश्यतां सौभाग्यमस्मै दत्त्वा यादास्वामि परेतना इमां समेन्द्रमेक्षासपुत्रासं स भागां कुरु दशास्यां पुत्रानादेः पदमेकादशं गृहे रोजनो रोजमानः शोभनो शोभमानः कल्याणः विष्णुस्त्वां रक्षतु चक्रवोत्वं जनकपूर्वं चक्रदक्षिणमपरङ्गतो वेदे गन्धको नस्ताद्यास्वतेरान्तरे तेस्ताः विघ्नो विघ्नदेशोत्प्रसादिन्द्रोद्भया दुःखाद्यमो वर्णो विक्रमात् कुबेरोद्धक्षया आदिगणसोनाद्यः मनः सर्वे रक्षन्तु रक्षाम् आत्मरक्षां कृत्वा रक्षाबंधन मुहूर्तस्य मुहूर्तो महांगन गृह्णन्तु सुमुहूर्तोस्तु सुप्रतिष्ठितमस्तु. అదిగో దేవదేవుడు స్వయంగా తాను కళ్యాణోత్సవ నిర్వహణకు నడుము కట్టి దీక్షాదక్షుడైద కంకణాన్ని ధరించి రమారమణిని భూరమణిని కూడా కంకణ విశేషం చేత సంభావించి కైంకర్యపరులకు ఆత్మరక్షారూపాత్మకమైన కంకణ విశేషంతో అనుగ్రహించి అదిగో తమ దివ్య కళ్యాణోత్సవ విశేషాన్ని సంపన్నం చేసుకుంటూ నిర్వహించుకుంటున్నారు. లక్ష్మీరమణ గోవిందా. अस्तदेवदेवस्य भगवतो नारायणस्य षट्पदे पुरुषोत्तमस्य श्रीनिवासस्वामिनः वैवाहिकोत्सवाङ्गत्वां तेन आगारकर्मकर्षे एतोन्विन्द्रमिति ज्ञाल्यं प्रोक्ष्य एतोन्विन्द्रं स्तवाम शुद्धं शुद्धेन साम्नः शुद्धैरुग्धैर्वा रुद्धांसं शुद्धासेर्वान् इन्द्रा शुद्धा शुद्धामृतमे इन्द्रा शुद्धं शुद्धो रत्नानि दासो शुद्धो भागं विदास्य वै देवा जन्मै जातं सामै जातं देव्याहो देव्याहो तारापरि इन्द्रो भैरि शास्या भगः अनवा समीराः मध्यञ्जयन्द्रमया इन्द्रभ्याको दर्शयामनोगोविन्दो ये धर्मग्राहं नित्य देवासो अधिभोजतमे देवे कदर्शयामन्तरा दुर्गा उज्जनिपापानं दिवालसो दिवालस्कन्दो भाद प्रतिवेदोगदाः तथैमनसो देवतुल्ये देव्यायो नप्ता गोद्याद यादवेदसात्रणं गृहीत्वा इदरेका गायत्रीं प्रोक्ष्य षण्मात्रमुल्लेख्य रेखायां स्कन्धमावाहयामि कनने पितृमावाहयामि स्कन्दने मनुमावाहयामि लोकीकाग्निमादाय यादवेदे अग्निश्चत्वायमे गर्भाः येन नमयोगो उदप्रदीका उदप्रज्वाल्या
उपावरोहेतग्निं निधाय अग्नाय वेतये ज्ञानाव्यदाते देवताच वर्षे अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवताधाप्रतम तत्सुरेणिवर्गो देवतरिमे देयो यो नाप्रचोदयात् ब्रह्मज्ञानमां वरुतान् ओम चतुरस्राकारमण्डले ओम भूः ब्रह्माण्डमावायामे प्रजापतिमावायामे हिरण्यगर्भमावायामे पितामहमावायामे ब्रह्मणे नमः सर्वोपजातश्च इदमात्मना तादारविन्दो इन्द्रमावायामे सोममावायामे यज्ञाङ्गमावायामे इंदुमावायामे चंद्रमावायामे सोमाय नमः सर्वोपजातश्च ब्रह्मं प्रोचिष्यामि आजदमानस्तु सप्तऋषीनागं प्रजापतिः सोमं प्रोक्ष्यामि आजदमानस्तु सप्तऋषीनागं प्रजापतिः ओम प्रोक्ष्य आत्मनादावमाधाय अदोतोज्यसरस्वतिः आपदाग्ने क्रोचदास्ता विष्णोस्तोपोच प्राज्ञापतमे अंतरिक्षाय स्वाहा भरेष्वशे स्वाहा परिष्करणकोत्तमिदाय विष्णोस्तोपोते दक्षिण विष्णोस्तोपोते ऋतासे ध्रुवासे तारुणासे विष्णुमावायामे सदा विष्णुमावायामे महाविष्णुमावायामे व्यापि नारायणमावायामे ब्रह्मं प्रोचिष्यामि रोचयज्ञमैत्वन्देवतावत्यजमानो अस्तु सप्तऋषीनागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजामानसे सोमं प्रोचिष्यामि रोचयज्ञमैत्वन्देवतावत्यजमानो अस्तु सप्तऋषीनागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजामानसे ओम प्रणय ओ वै गृह्णातु स वै गृह्णातु तस्मै वो गृह्णातु तस्मै वो गृह्णामि यो यो न प्रचोदयात् ब्राह्मणेन ओम प्रजापतिमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निसोममावाहयामि वसुनावाहयामि मरुदनावाहयामि रुद्रनावाहयामि अपपश्याम् ओम श्री महाविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनिमावाहयामि पूषाणमावाहयामि कक्षमावाहयामि कक्षदेवतसोममावाहयामि औपासने यज्ञमावाहयामि यज्ञदेवस्वां देवानावाहयामि सर्वदेवानावाहयामि आज्यभाग्ये प्रजापतियजुष्टनिर्वपामि अग्नियजुष्टनिर्वपामि वसुभ्यजुष्टनिर्वपामि मरुभ्यजुष्टनिर्वपामि रुद्रेभ्यजुष्टनिर्वपामि अपपश्याम् ओम श्री महाविष्णुवेजुष्टनिर्वपामि बृहस्पतियजुष्टनिर्वपामि आदित्येभ्यजुष्टनिर्वपामि अश्विनेभ्यजुष्टनिर्वपामि कोष्णेजुष्टनिर्वपामि कक्षाजुष्टनिर्वपामि कक्षदेवतसोमाजुष्टनिर्वपामि यज्ञदेवस्वां देवेभ्यजुष्टनिर्वपामि सर्वदेवेभ्यजुष्टनिर्वपामि द्रौपदी इमां लाजानाभवामे साम्राज्यकरणान् मम तुभ्यं संवदानां तदग्ने तनुमन्यतां ययं नाद्यो ज्ञातयो मम स्वाहा इमां लाजानाभवामे समृद्ध्यकरणान् मम तुभ्यं संवदानां सदग्नेरनुमन्यतां ययं नाद्योपग्नौ लाजानावन्ते दीर्घायुरस्तु पतिरेदन्तां ज्ञातयो मम स्वाहा इमां लाजानाववामे समृद्ध्यकरणान् मम तुभ्यं संवदानां सदग्नेरनुमन्यतां ययं नाद्योपग्नौ लाजानावन्ते दीर्घायुरस्तु पतिरेदन्तां ज्ञातयो मम स्वाहा ओम भूस्वाहा ओम भुवस्वाहा ओम सुवस्वाहा ओम भूर्भुवस्वाहा अदितेन मग्नस्ताः हनुमतेन मग्नस्ताः सरस्वतेन मग्नस्ताः देवतो दप्रासामे अस्य देवदेवस्य भगवतो नारायणस्य
श्रीनिवासस्वामिनः वैवाकोच्वाङ्गर्वाङ्गुदेन लाजोमान्ते विनानिग्ध सरुलोपप्राश्चित्तार्थं मनो देवादवैष्णवं मोक्षे हरितेन मन्यस्व हनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसोदप्रथम अतो देवा आवन्तनो यतो विष्णोर्विचक्रमे पृथिव्यासप्तदाम विश्वाः इदं विष्णुर्विचक्रमे त्रेधानि तदे पदं समूढपस्तपागुं श्रेयस्वाः त्रीणि पदाचक्रमे विष्णुर्गोपा अदाद्यः ततो धर्माणि धारयन् स्वाहा विष्णोर्गर्भाणि पस्थित यतो रथानि पद्मने इन्द्रस्य युज्योत्सका स्वाहा तद्विष्णोन् परमं पदकं सदा पश्यन्ति सूरयः दिवि वाचिक्षुदात् तस्वाहा तद्विप्रास पन्नवो जाग्रवां दसुन्दरे विष्णोद्यत्पन्मरग् स्वाहा ॐ भूस्वाहा ॐ भुवस्वाहा ॐ सुवस्वाहा ॐ भूर्भुवस्वस्वाहा अदितेन मग्धस्ताः हनुमतेन मग्धस्ताः तस्तेन मग्धस्ताः देवसोदप्रासावेः देवदेवस्य भगवतो नारायणस्य परे प्रोटोतमस्य श्रीनिवासस्वामिनः वैवाकोच्वाङ्गर्वाङ्गपदेन उपृष्टा अन्तहोमं मोक्षे अतिथेन मन्यस्व हनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसोदप्रथम यदस्य कर्मणोत्परिजमेद्भासो नमः कर अग्निष्वा त्रिष्टकृद्विद्वान् सरदंसो दङ्करोतु स्वाहा अग्नये शिष्टक्रुधे सोता उदेन कामानागं समर्त्रे स्वाहा अग्निये स्वाहा अग्निन्नाराय स्वाहा अग्निन्नपत्ये स्वाहा प्रजापतये स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वत्रैवानादिष्टं त्रिवानादिष्टं देवतामश्वै स्वाहा वास्तुपते नमः वास्तुपतये स्वाहा यन्मात्मानामिन्द्रो भूदग्धे तत्पुनरार्जातवेदो विचक्षणे स्वाहा पुनरग्निर्जग्दत्तात्मनिन्द्रो बृहस्पतिः पुनरस्वानन्दक्षोभ्यः स्वाहा इष्टेभ्यः स्वाहा वषणेभ्यः स्वाहा वैनमेष्टे स्वाहा निष्कृत्ये स्वाहा दौरार्घ्ये स्वाहा देवीभ्यः स्वाहा तनूभ्यः स्वाहा वृद्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा आश्रामे वेदोस्मै स्वाहा समिदसे तेजोसे चक्षुर्मे पाहि स्वाहा वायुर्धिमेः प्राणमे पाहि स्वाहा ब्रह्मणे धीमहि बुद्धिर्मे पाहि स्वाहा सप्तते अग्ने सप्तजस्तप्तदाम प्रियाणि सप्तोत्राब्दात्वा यजन्ते सप्तयो निर्वा प्रणस्वा घृतेन स्वाहा ऋतदानमिद्वानष्टप्रदेन ओर्नमहति मनसा प्रजापतये स्वाहा अग्निभुक्तगस्वाहा वेदभुक्तगस्वाहा देवभुक्तगस्वाहा जौभुक्तगस्वाहा पृथ्वीभुक्तगस्वाहा ओषधि वनस्पति गंधर्वा रजतेव भुक्तगस्वाहा अग्निर्जन्नगस्वाहा वेदिर्जन्नगस्वाहा जोजर्नगस्वाहा जौजर्नगस्वाहा पृथ्वीजर्नगस्वाहा ओषधि वनस्पति गंधर्वा रजतेव जर्नगस्वाहा समदाप्रदेन बोधमानमनसा प्रजापतये स्वाहा पूर्णात् उत्तमं जोहोमि पूर्णाहुति वै पूर्णाहुतिः आद्यते तेन इंद्राय जुहोमि स्वाहा पूर्णादं जोयत्वां पूर्णादमुहूर्तस्तु मुहूर्तो महाङ्कान् गृह्णन्तु सुमुहूर्तोऽस्तु अग्निस्तुपदो वेदस्तुपदो जोस्तुपदो पदवेस्तुपदो ब्रह्माद्यात्रोक्ताम् अदितेन मन्यस्व हनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसोदप्रासावे पवित्रं पवित्रं मे भूया स्वाहा पूर्णमस पूर्णं मे भूया स्वाहा दक्षिणायां नित्यां नित्यां गोत्वायां अदरायां देवस्यमद उत्तरद परदपनया ग्रंथे में सृज्य अग्नि प्रोक्ष्य अग्नि प्रोक्ष्य आप्यायन्तामाप अमृतया पृष्ठतयस्त्रिवं गच्छतनो सृष्टिमेर्ये स्वाहा स्वध्यन्तां देवासदनं स्वध्यन्तां देवासदनं स्वध्यन्तां पित्रोसदनं
तद्यन्तां पित्रोदनं भूतिस्मादेत् भस्ममालिप्य ललाटे मारतयो भूतिः बोधेस्मादेर्लपतेर्नित्यं तद्मयज्ञकृतं भवेत् आदित्यस्वो नमः त्रयायुतं जमुदग्नेकाशपत्रयायुतं यद्देवानां त्रयायुतं तन्मे अस्तत्रयायुतं दीर्घायुत्वाय बलाय तताय तदं वर्चसे नमः अपोहिष्टमयो भुवस्तानोज्ञे ददातन महेरण यजक्षसे यो वसुवतमोरसस्तस्य भाजयजनः उदतेर्वमातरः तस्मादनन्तमामभो यस्य कया यजिन्वद आपो जनयता जनः